संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में आप प्रत्याहारों के बारे में सारी जानकारी प्राप्त कर चुके हैं। इस पाठ में और एक नवीन विषय की जानकारी प्राप्त करेंगे। सर्वेषां स्वागतम्। प्राक्तन पाठे प्रत्याहारः बोधितः। तत्र कांश्चन प्रत्याहारान् परिशीलितवन्तश्च। यथा जस् प्रत्याहारः अस्ति, तत्र के वर्णाः अन्तर्भवन्ति? ज, ब, ग, ड, द इत्येते वर्णाः अन्तर्भवन्ति। यण् प्रत्याहारः प्रसिद्धः। तत्र य, र, ल, व क्रमस्तु तत्र हयवरट् लण् हयवरट्। लोके तो य, र, ल, व। सूत्रे तो य, व, र, ल इत्येवं क्रमः आश्रितः। एवं यण् प्रत्याहारे चत्वारः वर्णाः सन्ति इति। तथैव अच् प्रत्याहारः अयमपि प्रसिद्धः। तत्र अ, इ, उ, ऋ, लृ, ए, ओ, ऐ, औ इत्येते वर्णाः तत्र अंतर्भवन्ति इत्यपि अस्माभिः ज्ञातम्। अच् प्रत्याहारे केषाञ्चन वर्णानां दीर्घाः न दृश्यन्ते, एवमेव सर्वेषां वर्णानां प्लुताः न दृश्यन्ते। कथं? प्रथमदिने नाम प्राक्तनपाठे तत्र वर्णानां भेदाः मया उक्ताः, स्वराणां भेदाः अपि। तत्र ह्रस्वाः स्वराः सन्ति, दीर्घाः अपि सन्ति, प्लुताः अपि सन्ति इत्यपि बोधितम्। इदानीम् अस्य प्रश्नस्य आशयः अस्ति, माहेश्वरसूत्रेषु चत्वारि सूत्राणि स्वरान् बोधयन्ति। इदानीम् अयुण् इति सूत्रमस्ति, तत्र त्रयः वर्णाः, ऋ, अत्र द्वौ वर्णौ। अत्र ह्रस्वानामेव श्रवणमस्ति। आ इति दीर्घस्य वा आ इति प्लुतस्य वा श्रवणं नास्ति इति खलु भवतः प्रश्नस्य आशयः। एवं ऐऔच् इति सूत्रद्वयं, तत्र एचां ह्रस्वः नास्ति इत्यपि प्राक्तनपाठे उक्तं। किन्तु एकारस्यापि प्लुतः स्यादेव, ऐकारस्यापि प्लुतः स्यादेव, ओकारस्यापि प्लुतः स्यादेव, औकारस्यापि प्लुतः स्यादेव। तथैव पूर्वं ये पठिताः पञ्चवर्णाः तेषामपि प्लुताः स्युः। एवञ्च माहेश्वरसूत्रेषु स्वरबोधकानि यानि चत्वारि सूत्राणि सन्ति, तेषु सूत्रेषु सर्वेषां स्वराणां संग्रहः न जातः, सर्वेषां स्वराणां संग्रहः न सम्पन्नः इति प्रश्नकर्तुः आशयः अस्ति। इयञ्च शङ्का उदेत्येव। किन्तु अत्रापि पाणिनिः कञ्चन उपायम् आश्रितवान्। अतः तस्य उपायस्य ज्ञानार्थं प्राक् केचन विषयाः अस्माभिः ज्ञातव्याः भवन्ति। तज्ज्ञानार्थमेव न, प्रायः अन्यासु भाषासु इदं न चिन्तितं यत् के वर्णाः केभ्यः स्थानेभ्यः उत्पद्यन्ते, तेषाञ्च वर्णानां के प्रयत्नाः सन्ति इति। किन्तु भारतीय वैयाकरणैः शिक्षाशास्त्रकारैश्च इदं सम्यक् परिशील्य निश्चितमस्ति। एतेषां वर्णानाम् एतानि स्थानानि एते प्रयत्नाः, इदञ्च अवश्यम् अस्माभिः ज्ञातव्यम्।
तज्ज्ञातं चेत् भवतः प्रश्नस्य उत्तरमपि लभ्यते. पाणिनिना शिक्षा साक्षात् रचिता वा न वा इति न ज्ञायते, किन्तु पाणिनीयशिक्षात्वेन प्रसिद्धिं गताः काश्चन कारिकाः इदानीमपि सन्ति. पाणिनीयशिक्षा इति व्यवह्रियते. ततः विषयान् संगृह्य सिद्धान्तकौमुद्याः रचयिता भट्टोजिदीक्षितः स्वग्रन्थे कानिचन वाक्यानि तत्र निबबन्ध. तत् श्रावयामि, अनन्तरम् अत्र फलके यदस्ति तद् विवृणोमि. अहं कथयामि, भवन्तः भवत्यश्च अनुकथयन्तु. अकुह विसर्जनीयानां कण्ठः इचुयशानां तालु ऋटुरसाणां मूर्धा ऋतुलसानां दन्ताः उपूपध्मानीयानामोष्ठौ यमगणनानां नासिका च एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठम् वकारस्य दन्तोष्ठम् जिह्वामूलीयस्य जिह्वामूलम् नासिकानुस्वारस्य सिद्धान्तकौमुद्याः वाक्यानि इमानि. शिक्षायां यः विषयः प्रतिपादितः सः विषयः अत्र सङ्गृहीतः. एतेषां वाक्यानां विवरणम् अत्र अस्ति. किञ्चित् परिशीलयामः. अ आ आ कदाचित् भ्रान्तिर्भवति. अत्र अकारं विलिख्य त्रित्वसङ्ख्यां लिखन्ति. तदा किम् ओ इति उच्चारणीयमिति. तत्र लिपिं दृष्ट्वा अस्माकं भ्रान्तिरेव, किन्तु ओ इति प्लुतः न. प्लुतस्य उच्चारणं तु आगच्छ कृष्णा अत्र गौश्चरति. किन्तु अत्र त्रित्वसङ्ख्या किं बोधयति? अयं वर्णः मात्रात्रयोपेतः इति. अतः त्रित्वसङ्ख्या तत्र लिख्यते. अस्य अकारस्य आकारस्य प्लुतस्य च स्थानमस्ति कण्ठः. प्रयत्नः विवृतम्. केवलम् अहम् इदानीं पठामि, तेन ज्ञायते. इ इ ई इत्येतेषां वर्णानां तालु स्थानं विवृतं प्रयत्नः. उ उ ऊ इत्येतेषां वर्णानाम् ओष्ठौ स्थानं विवृतं प्रयत्नः. रू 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 इत्येतेषां वर्णानां मूर्धा स्थानं विवृतं प्रयत्नः. लृ अस्य दीर्घः नास्ति, लृ प्लुतः. अनयोः दन्ताः स्थानं विवृतं प्रयत्नः. एतेषां वर्णानां ह्रस्वाः न सन्ति. त ए अनयोः वर्णयोः कण्ठतालु स्थानं विवृतं प्रयत्नः. ऐ ऐ अनयोः कण्ठतालु स्थानं विवृतं प्रयत्नः. ओ ऊ अनयोः कण्ठोष्ठं स्थानं विवृतं प्रयत्नः. औ औ इत्यनयोः कण्ठोष्ठं स्थानं विवृतं प्रयत्नः. पाणिनिशिक्षायाम् इदं वर्णितमस्ति. अत्र केवलं स्वराः एव दर्शिताः. अकारः आवरणे कुतः स्थापितः? अत्र
अकारस्य पार्श्वयोः द्वे रेखे स्तः। कुतः? अकारस्य आकारस्य आकारस्य च प्रयत्नः विवृतम् इति उक्तम्। किन्तु अस्य अकारस्य प्रयोगे अन्यः प्रयत्नः भवति, संवृतप्रयत्नः इति। अतः अस्य प्रयोगकाले संवृतप्रयत्नः अस्ति इति सूचयितुम् अत्र रेखाद्वयं स्थापितम्। इदानीं सवर्णज्ञानार्थं वयम् उद्युक्ताः, तदा तन्नापेक्षितमिति कृत्वा अत्र केवलं रेखाद्वयेन तत् सूचितम्। इदानीम् अत्र व्यञ्जनानि सन्ति। अत्र क ख ग घ ङ च छ ज झ ञ ट ट ड ढ ण त थ द ध न प फ ब भ म इत्येते वर्णाः लिखिताः। वर्गीयव्यञ्जनत्वेन एतेषां व्यवहारः। अत्र य र ल व श ष स ह इत्येते वर्णाः लिखिताः। एतेषाम् अवर्गीयव्यञ्जनत्वेन व्यवहारः अस्ति। इदानीम् एतेषां स्थानप्रयत्नविवेकेन किमर्थं वर्गीयव्यञ्जनत्वम् एतेषां किमर्थम् अवर्गीयव्यञ्जनत्वम् इत्यपि ज्ञायते। एतेषां पञ्चानां वर्णानाम् अर्थात् क ख ग घ ङ इत्येतेषां कंठः स्थानं स्पृष्टं प्रयत्नः, च छ ज झ ञ इत्येतेषां पञ्चानां वर्णानां तालो स्थानं स्पृष्टं प्रयत्नः, ट ठ ड ढ ण इत्येतेषां पञ्चानां वर्णानां मूर्धास्थानं स्पृष्टं प्रयत्नः, त थ द ध न इत्येतेषां पञ्चानां वर्णानां दन्ताः स्थानं स्पृष्टं प्रयत्नः, प फ ब भ म इत्येतेषां पञ्चानां वर्णानाम् ओष्ठौ स्थानं स्पृष्टं प्रयत्नः। नाम प्रयत्नः एक एव, स्थानानि अन्यानि अन्यानि। अत्र पश्यन्तु, अत्रापि स्थानं प्रयत्नः इति स्थानप्रयत्नद्वयमपि दर्शितं, किन्तु एकैकः एव वर्णः अत्र लिखितः। यकारस्य तालुस्थानम् ईषत्पृष्ठं प्रयत्नः, रेफस्य मूर्धास्थानम् ईषत्पृष्ठं प्रयत्नः, लकारस्य दन्ताः स्थानम् ईषत्पृष्ठं प्रयत्नः, वकारस्य दन्तोष्ठं स्थानम् ईषत्पृष्ठं प्रयत्नः। अग्रे भवन्तः वक्तुं पारयन्ति वा? तत्र कदाचित् कुलालः भवति। एक भवान् पठतु। शकारस्य मूर्धास्थानम् ईषत्स्पृशं प्रयत्नः। सकारस्य दन्ताः स्थानम् ईषद्विवृत्तं प्रयत्नः। हकारस्य कण्ठः स्थानम् ईषद्विवृत्तं प्रयत्नः। अहम् आदौ उक्तवान्, एतेषां वर्गीयव्यञ्जनत्वेन व्यवहारः, एतेषाम् अवर्गीयव्यञ्जनत्वेन व्यवहारः इति। अत्र पश्यन्तु, एतेषां पञ्चानामपि वर्णानाम् एकमेव स्थानम्, एकैव प्रयत्नः, अतः एषः एकः वर्गः। तथैव पञ्चानामपि अस्ति, पञ्चानामपि वर्णानाम् एकमेव स्थानम्, एकैव प्रयत्नः, अतः अत्र एकैकः वर्णानां वर्गः अत्र अस्ति, अतः वर्गीयव्यञ्जनत्वेन व्यवहारः। अत्र पश्यन्तु, एकस्यैव यकारस्य तालुस्थानम् ईषत्पृष्ठं प्रयत्नः। सन्देहः भवति अत्रापि, शकारस्यापि तालुस्थानं यकारस्यापि तालुस्थानं, तयोः द्वयोः मेलनेन एकः वर्गः कुतो न भवति इति।
किन्तु प्रयत्नभेदः अस्ति। अतः प्रयत्नभेदो वा भवति स्थानभेदो वा भवति। अतः एकैकः अपि वर्णः कस्मिन्नपि वर्गे आत्मानं स्थापयितुं न पारयति। अतः अवर्गीयव्यञ्जनत्वेन व्यवहारः इति स्थानप्रयत्नविवेकेन इदमपि ज्ञातं भवति। किन्तु वयं किमर्थम् उद्युक्ताः ऐ उण् ऋलुक् एवं ऐ औच् इत्येतेषु सूत्रेषु सर्वेषां स्वराणां संग्रहः न जातः, तेषां का गतिः इति प्रश्नः कृतः। प्रश्नस्य उत्तरम् इदानीमपि नागतं खलु इति। इदानीम् इदमपि अत्र ज्ञातव्यमस्ति। पाणिनिः आह केचन वर्णाः सवर्णाः भवन्ति। तत्र सूत्रमस्ति तुल्यास्य प्रयत्नं सवर्णम्। तस्य सूत्रस्य तात्पर्यमपि अस्ति। येषां वर्णानां स्थानं प्रयत्नश्च समानौ ते वर्णाः परस्परं सवर्णाः भवन्ति। पुनरपि कथयामि। येषां वर्णानां स्थानं प्रयत्नश्च समानौ भवतः ते वर्णाः परस्परं सवर्णाः भवन्ति। एवं तर्हि अत्र केषां वर्णानां सावर्ण्यमस्ति? अ आ आ इत्येतेषां त्रयाणां सावर्ण्यमस्ति। ई ई ई इत्येतेषामपि सावर्ण्यम् अस्ति। यतः अत्र सर्वत्रापि एतेषां त्रयाणामपि वर्णानां सावर्ण्यम् अस्ति। कुतः? उत्तरम् अग्रिमपाठे वक्ष्यामि। अब आपके समझ में आ गया होगा कि सवर्ण क्या है। जिन वर्णों का उत्पत्ति स्थान और उच्चारण प्रयत्न समान है वह वर्ण सवर्ण है। रथस्यैकं चक्रं भुजगयमिताः सप्ततुरगाः निरालम्बो मार्गः चरणरहितः सारथिरपि रविर्गच्छत्यन्तं प्रतिदिनमपारस्य नभसः क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे रथस्यैकं चक्रं भुजगयमिताः सप्ततुरगाः निरालम्बो मार्गः चरणरहितः सारथिरपि रविर्गच्छत्यन्तं प्रतिदिनमपारस्य नभसः क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे। उपकरणं नास्ति इति वयं सदा दुःखम् अनुभवामः। किन्तु भगवन्तं सूर्यनारायणं स्मरन्तु। तस्य उपकरणानि कथं सन्ति? रथः अस्ति, तस्य रथस्य एकमेव चक्रं। सन्ति सप्ततुरगाः, किन्तु ते तुरगाः सर्पैः बद्धाः। पुनः सारथिरस्ति, यस्य सारथेः पादावेव न स्तः, अरुणः सः। कुत्र सः अटति? गगने। तस्य मार्गः एतादृशः निरालम्बः मार्गः।
तथापि प्रतिदिनं नभसः पारं याति, एकमपि दिनं सः न त्यजति। वयं तु सदापि कथयामः उपकरणं नास्ति, यदि स्यात् अहं किमपि कार्यं कर्तुं पारयेयम् इति। किन्तु सूर्यः प्रतिदिनम् एतादृशम् उपकरणं स्वीकृत्यैव स्वीयं कार्यं निर्वहति। अतः महतां क्रियायाः सिद्धिः सत्त्वेव भवति, उपकरणे न। अतः उपकरणं नास्ति इति अस्माभिः न रोदनीयम्, अस्माकं सत्त्वं परिशीलनीयम्। इस सुभाषित का अर्थ, भगवान सूर्य के रथ में सिर्फ एक ही चक्र है, उसके सातों घोड़े सर्प से बंधे हुए हैं, मार्ग भी टेढ़ा मेढ़ा है, रथ का सारथी भी पादविहीन है, फिर भी सूर्य प्रतिदिन आकाश में इस पार से उस पार अपने निश्चित समयानुसार भ्रमण करता है। अतएव कहा गया है कि कार्य की सफलता सामर्थ्य पर निर्भर होती है, न कि उपकरणों पर। पूर्वकाले कश्चन ऋषिः आसीत्। तस्य आश्रमः अरण्ये आसीत्। विद्याभ्यासार्थम् अनेके शिष्याः तस्य आश्रमम् आगच्छन्ति स्म। ऋषिः तान् सर्वान् प्रीत्या बोधयति स्म। गभीरमपि विचारं सरलया शैल्या बोधयति स्म सः। अतः तस्य कीर्तिः सर्वत्र प्रसिद्धा आसीत्। दूरदेशेभ्यः अपि बहवः शिष्याः आश्रमं प्रति आगच्छन्ति स्म। एकदा ऋषिः शिष्यैः सह अरण्ये सञ्चारं कुर्वन् आसीत्। तत्समये तेन एकः गोपालकः दृष्टः। गोपालकस्य पुरतः एका धेनुः तृणं चरन्ती मन्दगत्या गच्छति स्म। तस्याः कण्ठे एका रज्जुः बद्धा आसीत्। रज्ज्वाः अपरः अन्तिमः भागः गोपालकस्य हस्ते आसीत्। यथा यथा धेनुः तृणं चरन्ती अग्रे गच्छति स्म, तथा तथा गोपालकः ताम् अनुसरति स्म। धेनुं गोपालकं च प्रदर्शयन् ऋषिः शिष्यान् पृष्टवान्। तत्र गोपालकः धेनुः च दृश्येते खलु, भवन्तः वदन्तु, धेनुः बद्धा अस्ति उत गोपालकः इति। धेनुः एव बद्धा अस्ति इति एकः उत्तरम् उक्तवान्। तत्कथम् इति पुनः पृष्टवान् ऋषिः। धेन्वाः कण्ठे रज्जुः बद्धा अस्ति। धेनुः यत्र कुत्रापि न गच्छेत् इति तस्याः अन्तं गोपालकः गृहीतवान् अस्ति। अतः धेनोः एव बन्धनम् इति उक्तवान्। तदा ऋषिः उक्तवान्, वस्तुस्थितिः तथा न। वस्तुतः गोपालकः एव बद्धः अस्ति इति। तत् कथं? गोपालकः रज्ज्वा बद्धः नास्ति, सः तु स्वतन्त्रः एव अस्ति। तस्य बन्धनं कथम् इति कुतूहलेन पृष्टवान् अपरः शिष्यः। पश्यतु तावत् इति ऋषिः उक्त्वा गोपालकस्य समीपं गतवान्। भवान् हस्तेन गृहीतां रज्जुं त्यजतु इति उक्तवान्। गोपालकः रज्जुं त्यक्तवान्। तेन रज्जुः त्यक्ता अस्ति इति ज्ञात्वा धेनुः तत्र तत्र सञ्चारम् आरब्धवती। धेनुः यत्र यत्र सञ्चरति, गोपालकः अपि तस्याः पृष्ठभागे तत्र तत्र धावति स्म। एतद् प्रदर्शयन् ऋषिः सर्वान् शिष्यान् बोधितवान्। पश्यन्तु भवन्तः, रज्जुत्यागानन्तरं धेनुः स्वतन्त्रा जाता अस्ति। स्वच्छन्दतया सा विहरति। परन्तु रज्जुत्यागानन्तरं गोपालकः स्वतन्त्रः न आसीत्। धेनुः यत्र यत्र सञ्चरति तत्र तत्र एषः गच्छति। एवं धेन्वाः सञ्चारेण
एषः गोपालकः परतन्त्रीकृतः। यद्यपि गोपालकस्य कंठे रज्जुः न आसीत्, तथापि मोहपाशेन सह बद्धः आसीत्। एतदेव मायाबन्धनं नाम। मोहपाशेन एषः समग्रलोकः बद्धः अस्ति। ततः यावत् मोक्षं न प्राप्यते तावत् सुखं नास्ति इति ऋषिः बोधितवान्। धेनु गोपालकयोः उदाहरणद्वारा विचित्रबन्धनं शिष्यैः सर्वैः अवगतम् आसीत्। तेन सर्वे अपि शिष्याः सन्तुष्टाः अभवन्। इसी के साथ ये पाठ अब यहीं समाप्त होता है। अगले पाठ में आपसे फिर भेंट होगी। तब तक के लिए धन्यवाद।